जितं ते जित यज्ञभावना त्रयीं तनुं स्वां परिधुन्वते नमः यद्रो मगर्तेषु तस्मै नमः कारणसुकरायते रूपं तवै तन्ननु दुष्कृतात्मना दुर्दर्शनं देवयदध्वदात्मकं चन्दांसि यस्य त्वचि बर्हिरोम श्वाज्यं दृशितं नाशयो रिडोदरे चमसाः कर्णरन्ध्रे प्रासित्रमास्ये ग्रसने ग्रहास्तु ते यच्चर्वणन्ते भगवन्न गृहोत्रम् दीक्षानुजन्मपसदः शिरोधरम् त्वं प्रायणीयोदयनीयदंष्ट्रः श्रः जिह्वा प्रवर्गस्तव शीर्षकं क्रतोः चितयो सवनान्यवस्थितिः संस्ता वेदास्तव देवधातवः सत्राणि सर्वाणि शरीरसन्धित्वं सर्वयज्ञक्रतुरिष्टिबन्धनः नमो नमस्तेऽखिलयन्त्रदेवाता द्रव्याय सर्वक्रतवे क्रियात्मने वैराग्यभक्त्यात्मजयानुभाविता ज्ञानाय विद्या गुरवे नमो नमः दंष्टाग्रकोट्या भगवंस्त्वया धृता विराजते भूधरभूस्सभूधरा यथा वनान्निःसरतो दता धृता मतङ्गजेन्द्रस्य स पत्रपद्मिनी त्रयीमयं रूपमिदं च सौकरम् भूमण्डले नाध तदा धृतेन ते चकास्त्रीशृङ्गोडघनेन भूयसा कुलाचलेन्द्रस्य यथैव विभ्रमः संस्थापयैनां जगतां सतुस्तशां लोकयपत्नीमसि मातरं पिता विधेम चास्यै नमसा सह त्वया यस्यां स्वतेजोऽग्निवारणावधाः कः श्रद्धीतान्यतमस्तव प्रभो रसां गतया भुव उद्विबर्हणं न विश्वयोऽसौ त्वयि विश्वविश्वये यो माययेदं ससृजेति विस्मय विधुन्वता वेदमयं निजम् वपुर्जनस्तपः सच्च निवासि नो वयं सतासिकोद्धूतसि स वैवत भ्रष्टमतिस्तवैषते यः कर्मणां पारमपारकर्मणः विश्वं समस्तं भगवन् विधेहिषम् विश्वं समस्तं भगवन् विधेहिषम् इति श्रीमद्भागवतमहापुराणे तृतीयस्कन्धे श्रीवराहप्रादुर्भावो नाम त्रयोदशोऽध्यायः इति श्रीभूवराहस्तोत्रं सम्पूर्णम् जितं जितं ते जितयज्ञभावना त्रयीं तनुं स्वां परिधुन्वते नमः यद्रो मगर्तेषु तस्मै नमः कारणसुकरायते रूपं तवै तन्ननु दुष्कृतात्मना दुर्दर्शनं देवयदध्वत्मकं चन्दांसि यस्य त्वचि बर्हिरोम श्वाज्यं नाशयो त्रीडोदरे चमसाः कर्णरन्ध्रे प्रासित्रमास्ये ग्रसने ग्रहास्तु ते यच्चर्वणन्ते भगवन्न गृहोत्रम् दीक्षानुजन्मपसदः शिरोधरम् त्वं प्रायणीयोदयनीयदं श्रः जिह्वा प्रवर्गस्तव शीर्षकं क्रतोः सभ्यावसध्यं चितयो सवनान्यवस्थितिः संस्ता देवधातवः सत्राणि सर्वाणि शरीरसन्धित्वं सर्वयज्ञक्रतुरिष्टिबन्धनः नमो नमस्तेऽखिलयन्त्रदेवाता द्रव्याय क्रियात्मने वैराग्यभक्त्यात्मजयानुभाविता ज्ञानाय विद्या गुरवे नमो नमः दंष्ट्राग्रकोट्या भगवंस्त्वया धृता विराजते भूधरभूस्सभूधरा भुदर यथा वनान्निःसरतो दता धृता मतङ्गजेन्द्रस्य स पत्रपद्मिनी त्रयीमयं रूपमिदं च सौकरं भूमण्डले तदा धृतेन ते चकास्त्रीशृङ्गोडघनेन भूयसा कुलाचलेन्द्रस्य यथैव विभ्रमः संस्थापयैनां जगतां सतुस्तशां लोकयपत्नीमसि मातरं पिता विधेम चास्यै नमसा सह त्वया यस्यां स्वतेजोऽग्निवारणावधाः कः श्रद्धीतान्यतमस्तव प्रभो रसां गतया भुव उद्विबर्हणं न विश्वयोऽसौ त्वयि विश्वविश्वये यो माययेदं सश्रुजेति विस्मय विधुन्वता वेदमयं निजम् वपुर्जनस्तपः सच्च निवासि नो वयं सतासिकोद्धूतसि स वैवत भ्रष्टमतिस्तवैषते यः कर्मणां पारमपारकर्मणः विश्वं समस्तं भगवन् विधेहिषं। विश्वं समस्तं भगवन् विधेहिषम् इति श्रीमद्भागवतमहापुराणे तृतीयस्कन्धे श्रीवराहप्रादुर्भावो नाम त्रयोदशोऽध्यायः इति श्रीभूवराहस्तोत्रं सम्पूर्णम्